तस्मै पाणिनीये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मैत्रेयम्। ॐ नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्या सम्प्रदायकर्तृभ्यो ऋषिभ्यो मुनिभ्यो गुरुभ्यः। पूर्वं कौमुद्यां कर्तुः लक्षणं दृष्टवन्तः, स्वतन्त्रः कर्ता इति। तत्र स्वातन्त्र्यं नाम किम् इति बालमनोरमाधारेण भाष्ये उक्ताः पङ्क्तयः अपि पठिताः। अधुना वाक्यपदीये साधनसमुद्देशे कर्तृत्वविचारः कथं वर्तते इति कारिकामाध्यमेन ज्ञास्यामः। आदौ कर्तुः स्वातन्त्र्यस्य लक्षणं वदति, कर्तुः लक्षणं वदति। अत्र 6 विषयाः उक्ताः, कारिकाद्वये अपि 6 विषयाः उक्ताः। प्रागण्यतः शक्तिलाभात् न्यग्भावापादनादपि तदधीनप्रवृत्तित्वात् प्रवृत्तानां निवर्तनात् अदृष्टत्वात् प्रतिनिधेः प्रविवेके च दर्शनात् आरादप्युपकारित्वे स्वातन्त्र्यं कर्तुरुच्यते। 6 कारणानि उक्तानि। स्वातन्त्र्यं कर्तुः उच्यते इति, कर्तुः स्वातन्त्र्यम् उच्यते इत्यत्र 6 कारणानि उक्तानि। कानि तानि? प्रथमं कारणं वर्तते प्रागण्यतः शक्तिलाभात्। प्रागण्यतः शक्तिलाभात्। अन्यतः, अन्यतः नाम अन्यानि यानि कारकाणि वर्तन्ते, कर्तृकारकं विहाय अन्यानि कर्म, करण, संप्रदान, अपादान, अधिकरण इति यानि कारकाणि सन्ति, तेषां कारकाणां शक्तिलाभापेक्षया पूर्वं कर्तुः एव शक्तिलाभः भवति। अर्थात् क्रिया किमर्थं प्रवर्तते? फलसिद्धये खलु। क्रियायाः प्रवृत्तिः कृतः भवति फलसिद्ध्यर्थम्, अथवा काचित् क्रिया भवति नाम तत्र किञ्चित् फलं तु सिद्ध्यति। इष्टं वा अनिष्टं वा तद्भवतु अन्यत्। यत् फलं साधयितुं कारकाणि अन्यानि प्रवृत्तानि भवन्ति, तेषु कारकेषु आदौ शक्तिः कुत्र भवति? करणकारके वा, कर्मकारके वा, संप्रदानकारके वा, कर्तृकारके वा इति चेत् कर्तृकारके। अन्येभ्यः कारकेभ्यः शक्तिः आदौ कर्तरि एव लभ्यते, कर्तुः एव लभ्यते। अतः स्वातन्त्र्यं कर्ता इति उच्यते। तस्यैव कर्ता इति संज्ञा। यस्य आदौ शक्तिलाभः तस्य कर्तृसंज्ञा इति एतस्य अर्थः। अनन्तरं द्वितीयं कारणमस्ति न्यग्भावापादनादपि। न्यग्भावापादनं। न्यग्भावापादनं नाम किम्? न्यग्भावः नाम पूर्वं न्यग्भावः न्यग्भवनम् इति पठितं वाक्यपदीये एव साधनसमुद्देशे प्राक्। हस्तिविषये, हस्तिपकविषये न्यग्भावनं न्यग्भवनम् इति अधीतं। स एव अत्रापि न्यग्भावापादनं नाम किं? कर्तुः अधीनकरणम्, अर्थात् कर्तुः अधीने विद्यमानाः भवेयुः यथा तथा करणम् इति न्यग्भावापादनम्। अवगतं वा? न्यग्भावन आपादनम् इति न्यग्भाव आपादनं। न्यग्भाव आपादनं नाम कर्तुः वशे भवेयुः यथा तथा करणम् इति। कर्ता यः अस्ति तस्य अधीने भवन्ति करणकारकं वा कर्म, तस्य अधीने यथा भवेयुः तथा करणं यत्र अस्ति तस्य कर्तृत्वं, तस्य स्वातन्त्र्यत्वं, स्वातन्त्र्यम् इति। द्वितीयं कारणं। तृतीयं कारणं वर्तते तदधीनप्रवृत्तित्वात्। तदधीनप्रवृत्तित्वात् नाम कर्ता यावत्पर्यन्तं नायाति तावत्पर्यन्तं करणादीनां स्वयं प्रवृत्तिर्भवति वा? अर्थात्
देवदत्तः एव नास्ति तर्हि काष्ठानि स्वयं ज्वलनं व्यापारं कुर्वन्ति वा स्वयं पाककर्म कुर्वन्ति वा विक्लित्तिं साधयन्ति वा न खलु अतः तदधीनप्रवृत्तित्वात् नाम कर्तुः अधीने भवन्ति के करण कर्म संप्रदान अपादान अधिकरण इति कारकाणि एतानि सर्वाण्यपि कर्तुः अधीने भवन्ति इति तृतीयं कारणम् चतुर्थं वर्तते प्रवृत्तानां निवर्तनात् इति चतुर्थं कारणम् अर्थात् अधुना काष्ठानां कार्यं यदस्ति पाकसिद्ध्यर्थं तत् कार्यं सिद्धम् अनन्तरं किं करोति काष्ठानि बहिर्निष्कास्य तदुपरि जलं क्षिपति किमर्थम् अग्नेः शान्तिर्भवतु अधुना एतस्य प्रवृत्तिर्नापेक्षते एवम् ओदनं पक्वम् अतः स्थालीं चुल्ल्याः निष्कासयति इति किं करोति एषः तत्र यानि द्रव्याणि फलसाधनाय प्रवृत्तानि क्रियायां तेषां निवर्तनमपि कर्ता एव करोति एवं यः अन्यानि कारकानि फलसिद्धेः निवर्तयति सिद्ध्यनन्तरं निवर्तयति सः कर्ता भवति इति चतुर्थं कारणं पञ्चमं वर्तते अदृष्टत्वात् प्रतिनिधेः प्रतिनिधेः अदृष्टत्वात् नाम किम् इति चेत् काचित् क्रिया साधनीया पाकक्रिया एव साधनीया इति चिन्तयन्तु तत्र चुल्ली अपेक्षते स्थाली अपेक्षते एवं बहूनि द्रव्याणि अपेक्षितानि चुल्ली कदाचित् काष्ठ इन्धनैः चाल्यमाना भवति कदाचित् वायुना चाल्यमाना कदाचित् विद्युच्छक्त्या चाल्यमाना या कापि वा भवतु चुल्ली तत्र तापः अपेक्षते तावद् तन्निमित्तं द्रव्यं यत्किञ्चित् वस्तु यस्य कस्यापि वस्तुनः उपयोगः तत्र भवति इदं नास्ति चेत् अन्यत् इति तस्याः क्रियायाः सिद्धये अन्यस्याः कस्याश्चिदपि प्रतिनिधित्वं भवति इदं नास्ति चेत् अन्येन करोति क्रियायाः सिद्ध्यर्थम् इदमेव अपेक्षते इति नास्ति तादृशं यत्किञ्चित् प्रतिनिधिः अस्ति चेदपि तेन कार्यं सिद्ध्यति तथा अन्यत्र यत्र न सिद्ध्यति सः कर्ता भवति एषः नास्ति चेत् क्रिया एव न सिद्ध्यति अतः सः कर्ता भवति अदृष्टत्वात् प्रतिनिधेः प्रतिनिधिः तत्र न दृश्यते इति यत्र न दृश्यते सः कर्ता अनन्तरं प्रविवेके च दर्शनात् अनन्तरं वदति प्रविवेके च दर्शनात् प्रविवेके च दर्शनात् नाम किमिति चेत् कारकाणि अन्यानि न सन्ति चेदपि कर्ता तु दृश्यते अदृष्टत्वात् प्रतिनिधेः इति पुनः वक्तव्यं वा अदृष्टत्वात् प्रतिनिधेः नाम किं छेदनक्रिया कर्तव्या इति चिन्तयन्तु छेदनक्रियाकरणाय खड्गस्यापि उपयोगः भवति कुठारस्यापि उपयोगः भवति खड्गः नास्ति चेत् कुठारेण वा कार्यं कुर्मः लेखनक्रिया अपेक्षिता तत्र लेखनी नास्ति चेत् अङ्कन्या वा अन्येन केनापि लेखनक्रियां साधयामः येन केनापि अन्येन वयं क्रियां साधयितुं शक्नुमः परन्तु कर्तारं विना तथा क्रियायाः सिद्धिः न भवति प्रतिनिधिः तन्नास्ति चेत् अन्येन कार्यं सिद्ध्यति इति तथा तत्र न भवति इति अदृष्टत्वात् प्रतिनिधेः इत्यस्य अर्थः अनन्तरं क्षम्यतां मम प्रश्नः वर्तते प्रायः लेखनी नास्ति चेत् प्रायः अङ्कन्या साधितुं शक्यते वा तद् भवतु नाम द्रव्यम् अन्यत् किन्तु तादृशं कारकं तु आवश्यकमेव किल
तथैव कारकं तु अपेक्षते परन्तु किं वदति कारके यद्द्रव्यमस्ति कारके यद्द्रव्यं वर्तते वस्तु यस्मिन् शक्तिरस्ति क्रियायाः साधनाय अस्तु तस्य प्रतिनिधिः दृश्यते अस्तु अपि च अत्रैव अपरो प्रश्नः वर्तते अदृष्टत्वात् प्रतिनिधेः इदमेव अत्र प्रधानकारणम् इव दृश्यते प्रत्युत सर्वाणि अन्यानि अपि तत्र अङ्गकारणानिवत् भासन्ते अत्र किमर्थं प्रत्येकमपि पार्थक्येन लिखितमस्ति नाम सूचितमस्ति एतत् स्पष्टार्थं वस्तुतः अन्येष्वपि भेदः वर्तते पश्यन्तु प्रतिनिधिः न दृश्यते इत्येकं कारणम् अतः अपि एषः कर्ता वर्तते एतस्मिन् अन्येभ्यः कारकेभ्यः पूर्वमेव शक्तिः लब्धा अतः अपि एतस्य कर्तृत्वम् अस्ति इति एकैकं कारणं वदति अत्र कर्ता इति वक्तुम् एतानि सर्वाण्यपि तत्र दृश्यन्ते कर्तरि इति वदति मिलित्वा कर्ता इति वदति कर्ता एतानि सर्वाण्यपि कार्याणि करोति इति यथा एषः पिता इति वक्तव्यं चेत् एषः केवलं पोषयति तावदेव वा पालयति पोषयति तावता एव सः पिता भवति वा न खलु अन्यान्यपि कारणानि सन्ति एषः पिता इति वक्तुं तथा कर्ता इति वक्तुम् एतावन्ति सर्वाण्यपि कारणानि सन्ति कानिचन कारकाणि पूर्वं प्रवृत्तानि तानि निष्कासयति कार्यसमापनानन्तरम् अतः एषः कर्ता एतस्य प्रतिनिधिः न दृश्यते अतः एषः कर्ता अन्येभ्यः कारकेभ्यः प्राक् शक्तिः लभ्यते अतः एषः कर्ता अवगतं वा अवगतं किन्तु तत्र तस्य प्रतिनिधित्वं प्रतिपादिते सति तत्र साक्षात् न्यग्भावापादनमपि सिद्ध्यति किल किमर्थं पुनः पार्थक्येन वक्तव्यमिति तत्र सर्वत्रापि भेदः अस्ति खलु भेदः अस्ति सत्यम् ईषदेव भेदः अस्ति किन्तु तस्य प्रतिनिधित्वम् उक्ते अन्येषां नाम अन्यानि कारणानि वक्तव्यानि भवन्ति वा इति अवश्यं खलु अवश्यं वक्तव्यानि एकं कारणम् उक्त्वा एषः पिता इति वदामश्चेत् तदा न सिद्ध्यति खलु अवगतं वा उदाहरणं स्पष्टमेव भाति एकमेव कारणमिति कारणेन पिता इति न बहूनि कारणानि सन्ति तत्र एषः पिता इति वक्तुं केवलं यः पालयति पोषयति स एव पिता चेत् अन्यः कोऽपि यः पालयति पोषयति सोऽपि पिता भवति तथा नास्ति खलु यः जनयति अनन्तरम् इतोपि तथा कारणानि भिन्नानि सन्ति तथा अत्रापि अदृष्टत्वात् प्रतिनिधेः प्रविवेके च दर्शनात् एतदेव न इतोपि कारणानि वदति मञ्जूषायामपि प्रायः वाक्यपदीयादेव कारणानि वदति इति कारकचक्रप्रयोक्तृत्वं कर्तृत्वम् इत्यपि एकं लक्षणं तत्र दर्शयति मञ्जूषायां कारकचक्रप्रयोक्तृत्वं कर्तृत्वं नाम किं कारकाणि यावन्ति सन्ति करणकारकं सम्प्रदानकारकम् अपादानकारकं कर्मकारकम् एतेषां सर्वेषामपि प्रयोक्ता यः अस्ति सः कर्ता तावता अपि अलं भवति इदम् अवगतं वा अदृष्टत्वात् प्रतिनिधेः प्रविवेके च दर्शनात् नाम अन्यानि कारकानि न सन्ति चेदपि कर्ता दृश्यते अर्थात् वृक्षः अस्ति इति वदामश्चेत् अस्ति वर्तते भवति इति वदामः तदा किम् अस्ति भवति वर्तते विद्यते एधते इति यदा वयं क्रियापदानि वदामः तिङन्तापदानि वदामः तदा कर्तुः अवश्यं भानं भवति न वा अन्यस्य कस्यचित् कारकस्य भानं भवेत् न भवेत् परन्तु नूनं कर्तुः भानं भवति एवं न वा तथा अनुभूयते वा लोकेऽपि
स्पष्टमिदम्? एवं प्रविवेके च दर्शनात् इति षष्ठं कारणं वर्तते। इति एवं रूपेण आरादप्युपकारित्वे स्वातन्त्र्यं कर्तुरुच्यते। आरात् नाम दूरादपि दूरे विद्यमानः सन्नपि उपकारित्वं यत्र भवति तस्य कर्तृत्वं कर्ता इति तस्य व्यवहारः इति एवं प्रकारेण कर्तुः लक्षणं कारिकाद्वयेन बोधितम्। एतदुभयमपि कारके इति अधिकारे कारके इति यत् सूत्रम् अस्ति तत्र तस्य सूत्रस्य भाष्यं यद्वर्तते तत्र संग्रहरूपेण यदुक्तं तदत्र प्रपञ्चितं नाम विस्तरेण प्रतिपादितम् इति। अवगतं वा? किं वर्तते तत्र इति सकृत् पश्यामः। किं पुनः प्रधानं कारके इति भाष्ये एवं पंक्तयः सन्ति। किं पुनः प्रधानं कर्ता, किं पुनः प्रधानं कर्ता प्रधानं, कथं पुनः ज्ञायते कथं कर्ता प्रधानमिति यत् सर्वेषु कारकेषु सन्निहितेषु कर्ता प्रवर्तयिता भवति। सर्वेषु कारकेषु सन्निहितेषु कर्ता एव तेषां कारकाणां प्रवर्तयिता भवति। अतः तस्य कर्ता प्रधानत्वं तस्य इति उच्यते। भाष्ये पंक्तयः सन्ति तासाम् आधारेण एते कारिके द्वे च प्रतिपादिते इति वदति। अनन्तरं धर्मैरभ्युदितैः शब्दे नियमो न तु वस्तुनि कर्तुर्धर्मविवक्षायां शब्दात् कर्ता प्रतीयते। अनन्तरं वदति अत्र विषयः कः? अचेतनेषु तर्हि एवं विध धर्मकलापाभावात् कर्तृता न प्राप्नोति इत्याशङ्क्याः। एतावता यदुक्तं प्रागण्यतः शक्तिलाभात् न्यग्भावापादनादपि एतत् सर्वं चेतनेषु सम्भवति। देवदत्तः अस्ति, चैत्रः अस्ति, मैत्रः अस्ति, एवं चेतनाः सन्ति कर्तारः। तेषु अन्येषां कारकाणां प्रवर्तनं निवर्तनं पूर्वं शक्तिलाभः प्रधानत्वम् इदं सर्वं वक्तुं शक्नुमः। अचेतनानि यानि सन्ति यथा एधाः पचन्ति, स्थाली पचति, अग्निः दहति, एवं एतेषु प्रयोगेषु कथम् अचेतनानां कर्तृत्वम्, एधाः पचन्ति, स्थाली पचति, एतेषु कर्तृत्वं कथं सम्भवति इति प्रश्नः। अचेतनेषु तर्हि एवंविध धर्मकलापाभावात्, एवंविध धर्मकलापाभावः नाम पूर्वं यः धर्मः उक्तः सः न दृश्यते। कथम् अत्र कर्तृता इति आशंका। तदा इयं कारिका आरब्धा। धर्मैरभ्युदितैः शब्दे नियमो न तु वस्तुनि कर्तुः धर्मविवक्षायां शब्दात् कर्ता प्रतीयते। शब्दात् कर्ता प्रतीयते। अभ्युदितैः धर्मैः नियमः शब्दे नियमः। अभ्युदितैः धर्मैः, अभ्युदितैः नाम कथितैः उक्तैः एतैः धर्मैः। प्रागण्यतः शक्तिलाभात् इत्यादिभिः उक्तैः धर्मैः नियमः धर्मैः नियमः। एतैः धर्मैः योगः। धर्मैः योगः नाम धर्मसहितत्वं।
ये ये धर्माः पूर्वम् उक्ताः तैः योगः नाम तत्सहितत्वं तैः विद्यमानत्वं तैः लक्षणैः विद्यमानत्वं शब्दे धर्मैः नियमः शब्दे नियमः शब्दे नियमः नाम कः अर्थः एषः यः नियमः उक्तः सः शब्दे नियमः न तु वस्तुनि द्रव्ये नास्ति नियमः कर्तुः धर्मविवक्षायां नाम यत् पूर्वं यल्लक्षणम् उक्तं तल्लक्षणं यदि तत्र विवक्षितं कुत्र शब्दे शब्दात् कर्ता प्रतीयते शब्दादेव तानि तानि लक्षणानि प्रतीयन्ते ज्ञायन्ते इत्यर्थः पुनः वदामि धर्मैः अभ्युदितैः शब्दे नियमः न तु वस्तुनि पूर्वं ये धर्माः प्रतिपादिताः उक्ताः ते धर्माः शब्दे नियमः न तु वस्तुनि तेषां योगः शब्दे वस्तुनि नास्ति योगः नाम तानि लक्षणानि शब्दे विद्यमानानि न तु द्रव्ये विद्यमानानि अधुना चेतनम् अचेतनम् इति शब्दे वा वस्तुनि वा विचारः भवति वस्तुनि खलु एतद्वस्तु चेतनम् एतद् अचेतनम् इति वयं शब्दं वदामो वा वस्तु वदामो वा किं दृष्ट्वा वदामः वस्तु अतः अधुना एषः यः धर्मः उक्तः कर्तुः धर्मः सः धर्मः वस्तुनि न भवति अपि तु शब्दे भवति इति वदति अवगतं वा इदम् शब्दे नियमश्चेत् सः चेतनो वा अचेतनो वा इति विचारः एव न भवति अतः शब्दात् एव कर्ता प्रतीयते कर्तृधर्मविवक्षायां कर्तुः यल्लक्षणम् उक्तं तल्लक्षणं तत्र विवक्षितं चेत् शब्दादेव तत् प्रतीयते कर्ता प्रतीयते न तु वस्तुनः इति एतस्य अभिप्रायः अवगतं वा इदम् किन्तु तयोः तु नियतसम्बन्धः वर्तते किल शब्दार्थयोः अभेदसम्बन्धः तु अस्ति परन्तु अत्र शब्दस्य चेतनाचेतनविचारः भवितुं नार्हति वस्तुतः भिन्नौ तौ अभेद इति वदन्ति कदा अभेद इति वदति यदा भेदः अस्ति तदा एव खलु एवं न वा शब्दः अर्थः एता उभावपि भिन्नौ अतः एव अभिन्नौ इति वदन्ति शब्दादेव अर्थप्रतीतिर्भवति शब्दं विना अर्थप्रतीतिर्वा एवं अर्थः शब्दं विना वा न तिष्ठति इति कृत्वा उभयोः अभेदत्वं तादात्म्यं च अङ्गीकुर्वन्ति एवं न वा परन्तु पदार्थः भिन्नः शब्दः भिन्नः यतोहि एतत् स्पष्टतया ज्ञायते खलु शब्दे वयं चेतनाचेतनं वक्तुं शक्नुमः वा न शब्दस्य यः अर्थः भवति वस्तु पदार्थः तस्मिन् वयं चेतनाचेतनं वक्तुं द्रष्टुं वा शक्नुमः अतः एतावता किं सिद्धम् एवं पूर्वं यानि लक्षणानि उक्तानि कर्तुः प्रागण्यतशक्तिलाभात् न्यग्भावापादनादपि इति इमानि लक्षणानि एधाः पचन्ति स्थाली पचति इत्यादिषु वाक्येषु कर्तृत्वं वास्तविकं नास्ति चेदपि तत्र किं करोति शब्दे कर्तृत्वं यानि लक्षणानि उक्तानि तानि शब्देन युक्तानि शब्दे नियमः न तु वस्तुनि अर्थात् वस्तुना युक्तानि इति न शब्देन युक्तानि तानि लक्षणानि इत्यर्थः अतः तल्लक्षणं यत्र यत्र वक्त्रा आपादितुम् इष्टं तत्र तत्र कर्तृत्वं सिद्ध्यति
तत् वस्तु चेतनं वा अचेतनं वा भवतु नास्ति क्लेशः इति वदति। व्याकरणशास्त्रेण व्याकरणेन यः अर्थः शब्देन उच्यते स एव अर्थः तत्र स्वीक्रियते न तु वास्तविकः यः अर्थः स एव इति। नाम तस्य वास्तवि लोके तस्य प्रतीतिरस्ति वा न वा लोके तथा दृश्यते वा न वा इति भिन्नः विषयः। पूर्वमपि इदम् अस्माभिः अधीतं। बौद्धपदार्थः वस्तुतः लोके तथा व्यवहारः अस्ति वा न वा इति विषयः अपरः, परन्तु तस्य सिद्धिः तत्र विभक्तिसिद्धिः सर्वमपि व्याकरणेन सिद्ध्यते। तत्र कारकत्वं सर्वमपि व्याकरणेन अङ्गीक्रियते। तथैव अत्रापि अचेतनस्यापि कर्तृत्वं शब्देनैव खलु उच्यते। रथः गच्छति इति वदन्ति, रथे कर्तृत्वम् अस्ति। कथम् अत्र रथः सारथि विना गन्तुमेव असमर्थः, अचेतनः। कथम् अत्र रथो गच्छति इति प्रयोगः, अचेतनस्य कथं कर्तृत्वम् आगतम्? शब्दादेव। अवगतम्? वस्तुनि तु तादृशः धर्मः न दृश्यते, परन्तु शब्दे सः नियमः दर्शयितुं शक्यते इति अत्र प्रतिपादयति। अस्तु इति एतत् अत्र इदं समाप्तम्। अनन्तरं कारिका वर्तते। यदा च विवक्षाधीनं स्वातन्त्र्यं तदा इदमपि सिद्धं भवति इत्यतः एकस्य बुद्ध्यवस्थाभिर्भेदे च परिकल्पिते कर्मत्वं करणत्वं च कर्तृत्वं चोपजायते। इदं किं नाम आत्मानम् आत्मना हन्ति, आत्मानम् आत्मना हन्ति इति कश्चन प्रयोगः। आत्मा आत्मा उभयत्रापि आत्मा एव अस्ति। आत्मानम् आत्मना हन्ति। अत्र आत्मा एव एकत्र अन्यत् कारकं वर्तते, अपरत्र कारकान्तरम् अस्ति। एक एव पदार्थः, एकस्मिन् कारकान्तरम् अपरस्मिन् अन्यत् कारकं वर्तते। कथम् एवं सिद्धम् इति प्रश्नः। अतः तत्र तदेव अधुना कारिकया बोधयति। विवक्षाधीनं स्वातन्त्र्यम् इति यदा वदति तदा इदमपि सिद्धं भवति। किम्? एकस्य बुद्ध्यवस्थाभिर्भेदे च परिकल्पिते। एकस्य बुद्ध्यवस्थाभिः, बुद्धि अवस्था, बुद्धिकृत अवस्थाभिः भेदः परिकल्पितः। एषः भिन्नः पदार्थः, एषः भिन्नः पदार्थः इति यदा परिकल्पना क्रियते तदा कर्मत्वं करणत्वं च कर्तृत्वं चोपजायते। तदा एकस्यैव पदार्थस्य कर्मत्वमपि भवति, करणत्वमपि भवति, कर्तृत्वमपि भवति। आत्मा आत्मानम् आत्मना हन्ति इति किञ्चित् वाक्यम्। आत्मा आत्मानम् आत्मना हन्ति इति वाक्यम्। अत्र एक एव आत्मकर्ता अस्ति, कर्म वर्तते, करणम् अस्ति। कथमेवं सिद्ध्यति इति चेत् तत्र इदमेव बुद्ध्यवस्थाभिः भेदः परिकल्पितः। बुद्ध्यवस्थाभिः बुद्धौ कल्पित अवस्था, तत्र भेदः कल्प्यते। तेन एकस्यैव द्रव्यस्य कर्तृत्वं कर्मत्वं करणत्वं च सिद्ध्यति इति। अवगतं वा इदम्? एकस्यैव रूपभेदेन कारकभेदः सम्पन्नः, तेन एकस्यैव कर्तृत्वं करणत्वं सम्प्रदान कर्मत्वं च सिद्धम्। अत्र आत्मा इति यदस्ति तद्वस्तुतः असि खड्ग सदृशं साधनं नास्ति। तथापि तत्र वयं साधनत्वं
विवक्षया साधयामः तेन तस्य करणत्वं सिद्धम्। अतः हननक्रियायां तस्य करणत्वम्। इति एतत् सिद्धमत्र। हन्ति आत्मानमात्मना इत्येकस्यैव आत्मनः विवक्षा प्रापितरूपभेद अधीनः कारकत्रययोगः दृश्यते। सः वास्तवः कारकव्यवहारे न घटनामीति। न हि एकस्य वस्तुनः युगपद्भिन्नानेकरूपता शक्या अवसातुं न च अमूर्तस्य आत्मनः शस्त्रादिव्यापारजन्यवध संभवः विवक्षा तु शब्दनिबन्धना न विहन्यते अत्र। तथा हि बुद्धेः अवस्था प्रतिभासनानात्वं तदनुसारेण विवक्षया भेदपरिकल्पः शास्त्राद्युद्यमन निपातनव्यापारवान् हन्ति इति कर्ता। आत्मैव अत्र विषयभावापतितस्तथैव कर्म। सौकर्यातिशयविवक्षायां शस्त्रादिव्यापारस्य निरासे करणत्वम् आत्मनः। कथम् एतस्य कर्तृत्वं करणत्वं कर्मत्वं च सिद्धम् इति अत्र प्रतिपादयति। इतः वयं पुनः पश्यामः।